तृतीया पंक्ति अस्ति किं तृतीया पंक्ति अस्ति प्रथमं छन्दसामङ्गम् इति तृतीया पंक्ति। तर्हि पंक्तिद्वयम् आसन्नं ब्रह्मणस्तस्य तपसामुत्तमं तपः इति पंक्तिद्वयेन रक्षा ऊह आगम इति प्रयोजनत्रयम् उक्त्वा अग्रे वदति अंगम इत्युक्ते किमुक्तं तत्र मया पूर्वं प्रतिपादितं छन्दसां ज्ञानाय छन्दः छन्दः नाम वेदमन्त्राः वेदाः तेषां मन्त्राणां ज्ञानाय प्रथमम् अङ्गम् इति तस्मिन् विषये किञ्चित् विवरणं करणीयम्। प्रथमम् अङ्गम् इति उक्तं शिक्षा छन्दः अनन्तरं पुनः कल्पः ज्योतिषं तदनन्तरं निरुक्तं शिक्षा अनन्तरं व्याकरणम् इति अस्ति। तत्र शिक्षा कल्प व्याकरण निरुक्त ज्योतिष इति तत्र वदन्ति। तर्हि एतेषु तत्र एवमस्ति निरुक्ते कश्चन श्लोकः अस्ति वेदपुरुषस्य एका कल्पना अस्ति। तत्र एवं कथयति छन्दपादौ तु वेदस्य छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते। किं वदति? हस्तौ कल्पोऽथ पठ्यते। ज्योतिषाम् अयनं चक्षुः निरुक्तं श्रोत्रमुच्यते। शिक्षा घ्राणं तु वेदस्य मुखं व्याकरणं स्मृतम् इति अस्ति। कथमस्ति? एषः श्लोकः अत्र पूर्णरूपेण दत्तं नास्ति, केवलं मुखं व्याकरणं स्मृतम् इति दत्तमस्ति। तत्र वेदपुरुषस्य विविध अवयवाः प्रतिपादयति। छन्दशास्त्रस्य प्रतिपादनविषयः अस्ति। किं छन्दशास्त्रस्य प्रतिपादनविषयः? गायत्र्यादि छन्दो विवेकाय गायत्री अस्ति, तत्र भिन्न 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 छन्दः भवन्ति। छन्दः नाम छन्दो विवेकाय छन्दशास्त्रं पठनीयम्। पुनः द्वितीयं किमुक्तं? हस्तः कल्पः। कल्पस्य किं कार्यमस्ति? कल्पशास्त्र कल्प इति वेदाङ्गस्य किं कार्यमस्ति इति चेत् तत्र कल्पेन किं करणीयं भवति इति तत्र वेद प्रतिपाद्य कर्म प्रयोग अनुगमनाय टीका निर्माणं कथं करणीयम् इत्यादि इत्यादि कल्पसूत्राणि भवन्ति तत्र प्रतिपादयति। तदनन्तरं किं प्रतिपादयति? चक्षुः वेदपुरुषस्य चक्षुः ज्योतिषामयनं चक्षुः इति। ज्योतिषस्य प्रयोजनं किमस्ति? कर्मानुष्ठानाधिकरणीभूत तिथ्यादि तिथि वासरः समयः इत्यादीनां ज्ञानाय किम् आवश्यकं? ज्योतिषम् आवश्यकं। तर्हि ज्योतिषं नेत्रमस्ति। नेत्रे कस्य? वेदपुरुषस्य नेत्रमस्ति ज्योतिषं। निरुक्तं श्रोत्रमुच्यते। निरुक्तं किमस्ति? श्रोत्रमस्ति वेदपुरुषस्य। निरुक्तं श्रोत्रमस्ति, अर्थात् वेदार्थज्ञानाय निरुक्तस्य आवश्यकता अस्ति। निरुक्तमस्ति। शिक्षा घ्राणं तु वेदस्य। शिक्षाग्रन्थस्य किमस्ति? शिक्षाग्रन्थस्य उच्चारणविषयः वर्णोच्चारणविधिः शिक्षा। शिक्षा नाम किमस्ति? वर्णोच्चारणविधिः शिक्षा। तत्र उक्तमस्ति, मम स्क्रीन् मध्ये भवन्तः पश्यन्तु। वर्णाभिव्यक्तिजनक वायुसंयोगाधिकरणत्वेन कण्ठताल्वादिज्ञानाय शिक्षा इति। कथम् उच्चारणं करणीयं? कुत्र केचन शा षा सा सर्वेषां समानमस्ति। श ष सा सर्वं सा भवति, सर्वं सा भवति। अन्यदा वदति पुनः सर्पस्य सा इति वदति। अरे सर्पस्य सां विहाय अन्य कापि सा अस्ति वा? सा द्वयमस्ति वा? एकमेव अस्ति खलु। तर्हि सर्पस्य सा इति वदति चेत् अन्या सा का? तर्हि श ष सा एतद् उच्चारणं करणीयं चेत् यः शिक्षां जानाति स एव कर्तुं शक्नोति। शिक्षाम्
अध्यासः नास्ति चेत् तस्य कृते सर्वं सर्वं किं भवति सर्वं श अथवा सर्वं श अथवा सर्वं स इति भवति तेन किं भवति सकलः शकलो मा भूत् इति वदति सकलः इति वक्तुम् इच्छति परन्तु शकलः इति उच्चारणं भवति मुखं व्याकरणं स्मृतं व्याकरणं वेदपुरुषस्य किमस्ति मुखमस्ति सर्वेषु अवयवेषु मुखं प्रधानम् एव षडङ्गेषु व्याकरणं प्रधानम् इत्यर्थः तदेव तत्र उक्तं प्रथमं छन्दसामङ्गं छन्दसः वेद अध्ययनस्य अत्यन्तं प्रथमं छन्दसां ज्ञानाय वेद अध्ययनाय वेदमन्त्राणां प्रधानमस्ति व्याकरणम् इति ऋषयः प्राहुः तर्हि षडङ्गेषु मुख्यमस्ति प्रथममस्ति मुखं व्याकरणं प्राहुः मुखं व्याकरणं स्मृतम् इति तत्रापि कीदृशं व्याकरणं पाणिनीयं व्याकरणम् इति अस्ति तत्र पाणिनीयमेव व्याकरणं वेदाङ्गं न तु कौमारादिकं तस्य लौकिकप्रयोगमात्र ज्ञानार्थत्वादिति ध्येयं बहूनि व्याकरणानि भवन्ति विश्वे तानि सर्वाणि व्याकरणानि तथा प्रधानं नास्ति पाणिनीयं व्याकरणं प्रधानम् इति अस्ति पाणिनीयं व्याकरणं प्रधानं भिन्नभिन्नव्याकरणानि भवन्ति कोऽपि उपविश्य धरम्पेट मध्ये अपि उपविश्य व्याकरणं लिखेत् परन्तु तद् प्रधानमङ्गं न भवति व्याकरणं नाम पाणिनीयं व्याकरणं तत्र प्रथमं भवति इति आशयः तर्हि तत्र भवताम् इदानीं पेज् मध्ये भवन्तः तत्र द्रष्टुं शक्नुवन्ति वेदार्थज्ञानाय निरुक्तस्य गायत्र्यादि छन्दो विवेकाय छन्दशास्त्रस्य वर्णाभिव्यक्तिजनक वायुसंयोगाधिकरणत्वेन कण्ठताल्वादिज्ञानाय शिक्षायाः वेदप्रतिपाद्य कर्मप्रयोगानुगमनाय कल्पस्य कर्मानुष्ठानाधिकरणीभूततिथ्यादिज्ञानाय ज्योतिषस्य अपेक्षणीयत्वे अपि तेषां वेदरूपज्ञानाय नापेक्षा व्याकरणस्य तु किमस्ति शब्दसंस्कारद्वारा ऊहादिद्वारा च वेदस्वरूपज्ञानाय अपेक्षा इति तद् आसन्नं वेदाख्यस्य तेन कारणेन तद् वेदस्य अत्यन्तं समीपवर्ती अन्य पञ्च वेदाङ्गाः तावत् समीपवर्ती नास्ति अर्थज्ञानाय व्याकरणमेव अपेक्षितम् इति आशयः तेन कारणेन तत्र तद् आसन्नं वेदाख्यस्य ब्रह्मणः वेद इति कथ्यमानस्य ब्रह्मणः अत्यन्तं समीपवर्ती अस्ति व्याकरणं तर्हि व्याकरणस्य प्रयोजनं नाम व्याकरणस्य अध्ययनेन अत्यन्तं महत्त्वपूर्णं प्रयोजनमस्ति इति अत्र प्रतिपादितम् इति व्याकरणं बुधाः व्याकरणं प्राहुः इति अभवत् तस्य अर्थात् पुनः एकवारं बुधाः अन्वयं पश्यतु बुधाः ब्रह्मणः आसन्नं पुनः किमस्ति ब्रह्मणः आसन्नम् इति उक्तं तदनन्तरं तस्य ब्रह्मणः आसन्नं तपसां मध्ये उत्तमं तपः छन्दसां ज्ञानाय प्रथमम् अङ्गं च व्याकरणम् इति प्राहुः इति अन्वयः इति एतस्य कारिकायाः विस्तृतं विवरणं तर्हि अहं पूर्वमेव उक्तवान् एतस्याः कारिकायाः विवरणं किञ्चित् दीर्घं भवति इति इदानीं वयम् अत्र एतस्य कारिकायाः विवरणं समापयामः अहं पठामि कारिकां भवन्तः अपि अनुपठन्तु आसन्नं ब्रह्मणस्तस्य तपसामुत्तमं तपः प्रथमं छन्दसामङ्गं
प्रथमं छन्दसामङ्गम् प्राहुर्व्याकरणं बुधाः प्राहुर्व्याकरणं बुधाः। अस्तु अग्रे अग्रे गच्छामः वयम्। अग्रिमा कारिका अस्ति प्राप्तरूपविभागाय प्राप्तरूपविभागाय योवाच परमो रसः योवाच परमो रसः यत्तत् पुण्यतमं ज्योतिः यत् पुण्यतमं ज्योतिः ज्योतिः तस्य मार्गोऽयमाञ्चसः। तस्य मार्गोऽयमञ्चसः। पुनरेकवारं प्राप्तरूपविभागाय प्राप्तरूपविभागाय योवाच परमो रसः योवाच परमो रसः। यत्तत् पुण्यतमं ज्योतिः यत् पुण्यतमं ज्योतिः तस्य मार्गोऽयमाञ्चसः। तस्य मार्गोऽयमाञ्चसः। इति तत्र पदच्छेदं पश्यामः। प्राप्तरूपविभागायाः इति एकं पदं, प्राप्तरूपविभागायाः इति एकं पदं, यः वाचः परमः रसः यत् तत् पुण्यतमं ज्योतिः मार्गः अयम् आञ्जसः इति अस्ति। पुनरेकवारं पदच्छेदं वदामि। प्राप्तरूपविभागायाः यो वाचः यः वाचः परमः रसः यत् तत् पुण्यतमं ज्योतिः तस्य मार्गः अयम् आञ्जसः इति पदच्छेदः। अस्यां कारिकायां लाघवरूपं व्याकरणप्रयोजनं प्रतिपादयति। पञ्चप्रयोजनानि सन्ति खलु, रक्षा ऊह आगम लघु असन्देहः इति। तत्र लाघवरूपं व्याकरणप्रयोजनं व्याकरणाध्ययनप्रयोजनम् अस्यां कारिकायाम् अथवा अस्मिन् श्लोके विव्रियते। इदानीम् आरभ्य भवतां पुस्तके तत्र अस्ति। भवतां पुस्तके इतः परं विवरणं तत्र अस्ति। पश्यतु, अर्थप्रवृत्तितत्त्वानां एकनिमेषः। नास्ति वा भवतः पुस्तके तद्? एकनिमेषः। विधातुस्तस्य लोकानाम् इति अभवत्, पेज् नम्बर् पश्यतु, इतः आरभते पुनः श्लोकपर्यन्तम् अहं तद् यद् PDF प्रेषितवान् तत्र अस्ति। श्लोकस्य विवरणं भवताम् ओरिजिनल् टेक्स्ट् मध्ये अस्ति। एतदस्ति भवतां पुस्तके। पेज् नम्बर् पश्यतु, 22, पेज् नम्बर् 22 अस्ति खलु? पेज् नम्बर् 22 भवताम् अस्ति अस्ति। इतः अहं विवरणं करिष्यामि इदानीं। तर्हि अन्वयं पश्यामः। तत्र प्राप्तरूपविभागायाः इति प्रथमं पदम्। प्राप्तरूपविभागायाः इति
अर्थात कः अर्थः प्राप्त रूप विभागा नाम अर्थात वस्तुतः शब्दः अभिन्नमस्ति, तत्र भिन्न भिन्न भेदः नास्ति, तथापि तत्र पुनः अर्थात पश्यन्ति इति अवस्था अस्ति, तद् वयं पूर्वं पठितवन्तः, परा पश्यन्ति मध्यमा वैखरी इति। तत्र पश्यन्ति इति कृति पश्यन्ति नाभिसंस्थिता इति अस्ति, तत्र उपसंहृतक्रमः इति उक्तं, तत्र भिन्नं नास्ति, तत्र एकमेव अस्ति, परन्तु तद् उपसंहृतक्रमः अस्ति अथवा अभिन्नाद् संहृतक्रमाद् किं भवति, वैखरी पर्यन्तं यदा आगच्छति तर्हि वर्ण पद वाक्य इत्यादि रूपविभागाः भवन्ति। वस्तुतः भवन्तः पश्यन्तु, इदानीं वयम् एकदिनम् आदिनं कति वाक्यानां वयम् उच्चारणं कुर्मः, किम् एतानि वाक्यानि एवं वन बै इति अस्माकं मनसि भवति वा? तथा नास्ति, तथा नास्ति, तत्र क्रमः नास्ति। यदा वयं टेक्स्ट् बुक् मध्ये यदा एकदिनं वयं यद् वदामः, कति वाक्यानां वयम् उच्चारणं कुर्मः, तदेक पुस्तके लिखामः चेत् एक 200 पुटात्मक वही भवति, कॉपी बुक् भवति। किं भवताम् उदरे तावद् स्थानमस्ति वा प्रतिदिनम् एक कॉपी बुक् ततः गृहे अन्तः भवति इति? तथा नास्ति, तद् वस्तुतः एक टेक्निक् अस्ति, तत्र वस्तुतः अभिन्नमस्ति, तत्र क्रमः नास्ति। तद् यदा वयम् उच्चारणं कुर्मः तदा तस्य क्रमविभागः भवति। वस्तुतः किं भवति, प्राप्तः पूर्वं तस्य किं नास्ति, रूपविभागः नास्ति, रूपविभागः नास्ति, तस्य पूर्वं किमस्ति, रूपविभागः किमपि नास्ति। रूपविभागः नाम किमस्ति, वर्णं वर्णः पदं वाक्यम् इत्यादि रूपविभागः भवति खलु वैखरी मध्ये। यदा वयम् उच्चारणं कुर्मः वर्णाः भवन्ति, वर्णसंयोगेन पदं भवति, पदसंयोगेन वाक्यं भवति, तर्हि वर्ण पद वाक्यलक्षणः रूपविभागः प्राप्तः भवति। तत् पूर्वं नास्ति, पूर्वं तु पश्यन्ति इति अवस्थायाम् एकमेव। तद्दिने अहं स्टार्टिङ्ग् प्रथमदिवसे अहम् उक्तवान्, वस्तुतः यदा पक्षिणाम् अण्ड इव, पक्षिणाम् अण्डः तस्य अन्तः जलरूपेण रसरूपेण सर्वं तिष्ठति, परन्तु यदा बहिरायाति तदा किं भवति, तत्र तस्य चञ्चू भवति, नेत्रे भवति, सर्वं भवति, पङ्खः भवति, सर्वं भवति, परन्तु यदा तस्य द्रवरूपः अन्तः भवति अण्डस्य, तत्र किमपि नास्ति, तत्र केवलं जलमेव अस्ति, द्रवः एव अस्ति, कललम् इत्युच्यते, तदेव भवति। परन्तु यदा तस्य समये बहिरायाति, अण्डात् बहिरायाति, तदा किं भवति, तदा तद् पक्षी भवति, तस्य सर्व अवयवयुक्तं भवति, प्राप्तरूपविभागः भवति, प्राप्तरूपविभागः भवति। एवं शब्दः अपि एवमस्ति, पश्यन्ति इति अवस्थायाम् एकमेव अस्ति, तत्र कोऽपि क्रमः नास्ति। यदा वैखरी मध्ये यदा आगच्छति तत्र किं भवति, वर्ण पद वाक्यरूपेण तस्य विभागः भवति, कल्पितः विभागः एषः। एतद् वस्तुतः सत्यं नास्ति। तर्हि प्राप्त रूपविभागः यया इति प्राप्तरूपविभागा इति, प्राप्तरूपविभागा वाक्, प्राप्तरूपविभागायाः इति षष्ठी, विभागायाः वाचः, प्राप्तरूपविभागा वाक्, प्राप्तरूपविभागा वाक् स्त्रीलिङ्गमस्ति, तस्य षष्ठी विभक्ति प्राप्तरूपविभागायाः वाचः, वाचः वाचः इति शब्दात्मनः, प्राप्तरूपविभागायाः वाचः यः परमः रसः, यः परमः रसः अर्थात् तस्य सर्वोत्कृष्ट सारः इत्यर्थः। शब्दतत्त्वस्य शब्दात्मनः परमः सारः, कस्य शब्दात्मनः, प्राप्तरूपविभागस्य शब्दात्मनः, प्राप्तरूपविभागायाः वाचः, वाक् इति एकमेव अस्ति,
वाक् इति एकमेव अस्ति, तस्य भेदः नास्ति, परन्तु तद् वैखरी मध्ये किं भवति, रूपविभागं प्राप्नोति, रूपविभागं प्राप्नोति। तर्हि तादृशस्य प्राप्तरूपविभागायाः यः परमः रसः, तस्य सर्वोत्कृष्टसारः किं भवति, यत् तत् पुण्यतमं ज्योतिः। तर्हि सा तादृश अत्यंत श्रुति प्रसिद्धा सा शब्दप्रभा ज्योतिः, शब्दो नाम ज्योतिः। तर्हि अस्य ज्योतिः तस्य प्राप्तये अर्थात् परमो रसः यः भवति यत् तत् पुण्यतमः पुण्यतमम् इति उक्तं, पुण्यतमं ज्योतिः, ज्योतिः नपुंसकलिङ्गं, यत् तत् पुण्यतमं ज्योतिः अर्थात् सर्वोत्कृष्टसारः यदस्ति तत् श्रुति प्रसिद्ध अत्यंत श्रेयस्कर शब्दप्रभा ज्योतिः किं भवति, तस्य ज्योतिः अस्ति तस्य प्राप्तये, प्राप्तये इति अत्र नास्ति, प्राप्तये इति अस्माभिः करणीयं। तर्हि यद् तत् पुण्यतमं ज्योतिः यः परमः रसः शब्दतत्त्वस्य यः सारः, शब्दात्मनः यः सारः, तादृशं ज्योति शब्दप्रभा तस्य प्राप्तिनिमित्तम् इति, तस्य इति अस्ति, प्राप्तये इति कंसे करणीयं, प्राप्तये इति कंसे करणीयम्, अर्थात् तस्य ज्योतिषः प्राप्तये, शब्दतत्त्वस्य प्राप्तये किं करणीयं, किमस्ति, आञ्जसः मार्गः। आञ्जसः इति शब्दस्य कः अर्थः, आञ्जसः इत्युक्ते सरलः इति अर्थः, आञ्जसः इत्युक्ते सरलः मार्गः, अत्यन्त सरलः मार्गः उपायः अस्ति, उपायः अयं भवति, अयं भवति इत्युक्ते अयं व्याकरण आगमः भवति इत्यर्थः। इत्युक्ते शब्द साक्षात्काराय अत्यन्तं सरलः उपायः अस्ति किं, व्याकरण आगमः, व्याकरणशास्त्रम् इति अस्ति। तदेव तत्र लाघवं प्रतिपादयति। तर्हि एतस्य विषये इदानीम् अहम् एवं करिष्यामि, एतद् एतस्य सामान्यरूपेण अन्वयार्थः, परन्तु एतस्य विवरणं करणीयं भवति। एतस्य अन्वयार्थः एषः, प्राप्तरूपविभागायाः वाचः यः परमः रसः यत् तद् पुण्यतमं ज्योतिः तस्य प्राप्तये, तादृश ज्योति तस्य प्राप्तये आञ्जसः मार्गः, अत्यन्त सरलः मार्गः किं भवति, व्याकरणागमः भवति, अयं भवति इति सामान्य अन्वयार्थः। परन्तु एतस्य समन्वयः करणीयः। समन्वयकरणं वयम् अग्रिमवर्गे कुर्मः। इदानीं 9:00 अभवत्, तर्हि वयम् एवं कुर्मः, इदानीम् अत्र अन्वयार्थेन सह वयम् अत्र तिष्ठामः। एतस्य विवरणम् अहम् अग्रिमवर्गे करिष्यामि।